हरिः ॐ नमस्ते रुद्रमण्यव उतो तैखवे नमः बाहुभ्यामुते नमः चाते रुद्रशिवा तनुरघोरा पापकाशिनी तयानस्तनवासन्तमया गिरिसन्ताभिचाकसीः जामिकुङ्गिरिसन्तहस्ते विवर्खस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत्ता शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयस्मागुं सुमना असत्त अद्यवोचादधिभक्ता प्रथम दैव्यो विकक अहिंच सर्वा जम्भयञ्च सर्वा च जातु धान्यो धराचिः पराशुभ असोजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जैचैनगुं रुद्रा अवितोदिच्य श्रिताः सहस्रशो वैखा गुंहेड इमहि असोजो वसन्व्रतिनीलगिब्रो विलोहितः उतैनं गोपा अदृश्यनदृश्यनुदाहर्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलगिव्राय सहस्राक्षाय मे दुःखे अथो जे अस्य सतवानो हन्तेभ्यो कर्णमः प्रमुञ्चधर्मान्स्त्रिमुभयो रात्रिन्योज्यां जासते हस्ता इखवः पराता भगवो वप वृजन्धनुः कप्रदिनो विशल्यो बाणवा उत अणिसन्नस्य जा इखव आभुरस्य निखङ्गदिः जाते हितिमे दुष्टमहस्ते बभूवते तनुः तयास्मा विश्वत स्मया परिभुज परिते धन्वनो हितिरस्मा विडक्तो विश्वतः अथो ज इकोदिस्तवारे स्मन्निदेहितम् अवतित्यधनुष्टागुं सहस्राचते कुदि निसृल्यजस्ल्यानामुखा शिवो नः सुमना भव नमस्त आयुधायानातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यन्तव धन्वने मानो महन्तमुत मानो अर्वकमान उच्चिन्तमुत मान उच्चितं मानो बदेहि पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररीरिखः मानस्तोकेतन एमान आयुखि मानो गोखो मानो स्वेखुरीरिखः मानो वीरानुद्रभामिनो बधिरेह विक्मान्तः सदमित्वा हवामहे नवो हिरण्यवाहवे सेनाने दिशाञ्च बत नवो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां बत नमो नमः सुस्मिज्जरायतिवेखे मतिपतिना पत नमो नमो हरिकेशायो पवेतिने पुष्टानां बत नमो नमो बबलसाय व्याधिनीनां पत नमो नमो भवस्यहेतिं जगतां बत नमो नमो रुद्राय ततायने क्षेत्राणां बत नमो नमः सूताय हन्ते बनान पत नमो नमो रोहिता स्तवत विच्छाणां पत नमो नमो भुवन्ताय वारिवस्कृतायो खादेन पत नमो नमो मन्त्रेणे वाणिजाय कक्षाण पत नमो नम उच्चे गोर्खाय क्रन्द्रायते पतीनां पत नमो नमः स्नायतया धावते सतवान् पत नमो नमः सहमान यनेभ्यादिन आभ्यादिनीन पत नमो नमो निखङ्गिणे ककुभायस्तेनानां पत नमो नमो निचेरवे परिचरायारण्यान् पत नमो नमो वञ्चते परिवञ्चते स्थायूनां पत नमो नमो निखङ्गिण इखोधिमते तस्कराणां पत नमो नमः
श्रीकायिभ्यो जिखागुंसद्भ्यो मुगर्तां वत ए नमो नमः श्रीमद्भ्यो नक्तचारद्भ्यो वृकितानां वत ए नमः नमो विष्णे खिणे गिरिसराय कुलञ्चान वत ए नमो नमः इखोमद्भ्यो धन्वाय विश्वो नमो नमः आतन्वानेभ्यः प्रत्यदधाने विश्वो नमो नमः आयच्छद्भ्यो सदे विश्वो नमो नमो वृषद्भ्यो विदे विश्रवो नमो नमः सोपद्भ्यो जाग्रद् विश्वो नमो नमः शयानेभ्य आसेने विश्वो नमो नमस्तिष्ठद्भ्यो तावद्रि विश्वो नमो नमः सवाभ्यः सभापति विश्वो नमो नमो स्वेभ्यो सवति विश्वो नमो नमः आभ्याधिनेभ्यो विविधयन्ति विश्वो नमो नमः गणा विस्त्रिगुंहते विश्वो नमो नमो गणेभ्यो गणपति विश्वो नमो नमो भ्रातेभ्यो भ्रातापति विश्वो नमो नमो ग्रीसेभ्यो ग्रीसपति विश्वो नमो नमो विरूपेभ्यो विश्वरूपे विश्वो नमो नमः सेनाभ्यः सेनानि विश्वो नमो नमो रथेभ्यो अरथे विश्वो नमो नमः क्षत्रेभ्यः संग्रहे त्रिविश्वो नमो नमो महद्भ्यो अर्वके विश्वो नमः नमस्तेभ्यो रथकारे विश्वो नमो नमः कुलालेभ्यः कर्मारे विश्वो नमो नमो निखादेभ्यः पुञ्जष्टे विश्वो नमो नमः स्यूनिभ्यो मृगये विश्वो नमो नमः सोभ्यः सोपति विश्वो नमो नमः भवाय च रुधिराय च नमः शरैवाय च पशुपतये च नमः नीलगिव्राय च शितिकण्ठाय च नमः कवर्दिने च बुलस्तकेशाय च नमः सहस्राक्षाय च सदन्वने च नमः गिरिशायाय च शिविष्टाय च नमः मेढुष्टमाय च कुमते च नमः ह्रस्वाय च वामनाय च नमः बृहते च वृषीयसे च नमः वृद्ध्याय च सवृधे च नमः ग्राय च प्रथमाय च नमः आसवे च जिराय च नमः शिगिर्याय च शिभ्याय च नमः उम्र्याय च वसन्याय च नमः नादेयाय च द्वीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भ्याय च नमो जखण्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्ज्याय च नमो जाम्याय च क्षम्याय च नमः शुल्क्याय च वसन्याय च नमः उर्वजाय च खल्याय च नमः मण्याय च कक्षाय च नमः श्रैवाय च प्रतिश्रैवाय च नमः आसुखेणाय च सुरथाय च नमः शूराय च भवेदिने च नमः विलिमिने च कवचने च नमः वरिमिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च मृमिषाय च नमो निखङ्गिणे चेखुदिमते च नमस्त्रिणे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पाठ्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च शास्त्र्याय च नमो नादेयाय च वैसन्ताय च नमः कोप्याय च वाट्याय च नमो वृद्ध्याय च ताप्याय च नमो मिग्ध्याय च विद्युत्याय च नमो वरिख्याय च वरिख्याय च नमो मात्याय च रेश्म्याय च नमो वास्तुवाय च वास्तुपाय च नमः सोमाय च रुधिराय च नमस्ताम्राय च अरुणाय च नमः संघवे च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रीवदाय च दूरीवदाय च नमो अन्त्रे सहनेयसे च नमो वृषेभ्यो हरिकेशेभ्यो नमस्तराय नमः संभवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः
नमः पाड्याय च वाड्याय च नमः प्रतरणाय च तरणाय च नमः स्त्रिथ्याय च कुल्याय च नमः ससेप्याय च फिन्याय च नमः सिगत्याय च प्रवर्ज्याय च नमः किगुंसिदाय च क्षेणाय च नमः कवर्दिने च बुलस्ताय च नमो हिरण्याय च प्रवर्त्याय च नमो व्रज्याय च गोष्ठ्याय च नमः तल्प्याय च गिहज्याय च नमो हृदज्याय च निविख्याय च नमः काट्याय च गौरेष्ट्याय च नमः सुगत्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय च लाप्याय च नमः उरिव्याय च सुरिव्याय च नमः पर्णाय च पर्णसदाय च नमो उद्ग्रमाणाय च विघ्नते च नमो आखिदते च परखिदते च नमो इकृद्भ्यो धनु कृद्वित्सवो नवो नवो वः किरीकेभ्यो देवानागुंहृदेभ्यो नमो विचित्केभ्यो नमो विचित्केभ्यो नम आनिर्हतेभ्यः दार्पे अन्धसस्पति दरिद्रनीललोहित आसम्प्रजानामेखां पशूनां वीरमारुं मुञ्चनः किञ्चनाममत इमा रुद्राय तवसे कपर्दिने छेद्वीरा यप्रहरा महीमतेः जथा समस्तद्विपदे चतुष्पदे विश्वं पृष्ठं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः विशिवा विश्वाहा वेखजि शिवा रुद्रस्य वेखजि तयानो मृडजीवसि परिणो रुद्रस्य हितिमिणक्तु परितैकस्य दुर्मतिरघायुः अवस्थिरामगवस्थानुको मे दुष्टतोकायतनय यमृड मे दुष्टमशिवतमशिवो नः सुमना भव परमे मृच्य आयुधनिधाय कृतिं वसान आसरपिनाकं विवृधा गाहि विकीर्द्रविलोहित नमस्ते अस्तु भगवः दास्ते सहस्रगुंहे तयोनेवस्मनि वन्पन्तु ताः सहस्राणि सहस्रशो बाहुस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां माते खागुंसहस्रयो जने वदनमानि तन्मसि अस्मिन् महत्रणवेन्तरिक्षे भवा अधि ते खागुंसहस्रयो जने वदनमानि तन्मसि नीलगिव्राहासिति कण्ठादिवगुं रुद्रा उपसृताः ते खागुंसहस्रयो जने वदनमानि तन्मसि नीलगिव्राः सितिकण्ठाः सर्व अधः क्षमाचराः ते खागुंसहस्रयो जने वदनमानि तन्मसि जे वृक्षे जे वृक्षे कुसुमिञ्जराणि लगिव्राविलोहिताः ते खागुंसहस्रयो जने वदनमानि तन्मसि जे भूतानामधिपतयो विशिखासः कप्रदिनः ते खागुंसहस्रयो जने वदनमानि तन्मसि ते पथाम्बतिरच्छ एलवृदा आयुर्जुदः ते खागुंसहस्रयो जने वदनमानि तन्मसि जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणः ते खागुंसहस्रयो जने वदनमानि तन्मसि जिन्ने कुविदयन्ति पात्रे कुविवतो जनान् ते खागुंसहस्रयो जने वदनमानि तन्मसि ज एतावन्तः भूय गुंसस्व दिशो रुद्रावितस्थिरे ते खागुंसहस्रयो जने वदनमानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे खाम्रकमिकवः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीचि द्रशोदीचि द्रशोर्ध्वाः तेभ्यो नमो अस्तु तेन वन्तु तेनो मृडयन्तु ते जदिस्मो जस्सनो दृष्टितमे खञ्जम्भे दद्मः नमस्तु रुद्रेभ्यो जिन्दरिच्छे जे खाम्बात इखवः
तेभ्यो दश प्राची दश दक्षिणा दश प्रतीचि द्रशोदीचि द्रशोर्ध्वाः तेभ्यो नमो अस्तु तेन वन्तु तेनो मृडयन्तु ते जदिस्मो जस्सनो दृष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे कामन्नमिखवः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीचि द्रशोदीचि द्रशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जदिस्मो जस्सनो दृष्टितमेखाञ्जम्भे दद्मः हरिः ॐ